ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरु काञ्चन सन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पति कवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः जीवां पातु सुराचार्यो नासां वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजांगागिरिसः पातु करो पातु शुभप्रदः स्तनो मे पातु वागीशः कुक्षी मे शुभलक्षणः नाभिकेव गुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगवध्यं उरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादो विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षन्मे सर्वतो गुरुः इत्येतकवचं दिव्यं त्रिसन्ध्यं य पठेन्नरः सर्वं कामवाप्नोति सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरु काञ्चन सन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पति कवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः जीवां पातु सुराचार्यो नासां वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजांगागिरिसः पातु करो पातु शुभप्रदः स्तनो मे पातु वागीशः कुक्षी मे शुभलक्षणः नाभिकेव गुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगवध्यं उरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादो विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि
रक्षन्मे सर्वतो गुरुः। इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वं कामवाप्नोति सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पतिकवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः। जीवां पातु सुराचार्यो नासां वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजांगागिरिसः पातु करो पातु शुभप्रदः। स्तनो मे पातु वागीशः कुक्षी मे शुभलक्षणः। नाभिकेव गुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगवध्यं उरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादो विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षन्मे सर्वतो गुरुः। इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वं कामवाप्नोति सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पतिकवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः। जीवां पातु सुराचार्यो नासां वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजांगागिरिसः पातु करो पातु शुभप्रदः। स्तनो मे पातु वागीशः कुक्षी मे शुभलक्षणः। नाभिकेव गुरुः पातु मध्यं पातु सुखप्रदः।
कटिं पातु जगवध्यम् उरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादो विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षन्मे सर्वतो गुरुः इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वं कामवाप्नोति सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पतिकवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः जीवां पातु सुराचार्यो नासां वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजांगागिरिसः पातु करो पातु शुभप्रदः स्तनो मे पातु वागीशः कुक्षी मे शुभलक्षणः नाभिकेव गुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगवध्यम् उरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादो विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षन्मे सर्वतो गुरुः इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वं कामवाप्नोति सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभो बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पतिकवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णो सुरगुरुः पातु नेत्रे मे अभीष्टदायकः जीवां पातु सुराचार्यो नासां वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजांगागिरिसः पातु
करो पातु शुभप्रदः, स्तनो मे पातु वागीशः, कुक्षी मे शुभलक्षणः, नाभिकेव गुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगवध्यम्, उरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो, पादो विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि, रक्षन्मे सर्वतो गुरुः। इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः, सर्वं कामवाप्नोति, सर्वत्र विजयी भवेत्। ॐ श्री बृहस्पतये नमः। ब्रह्मा मुरारी स्फुरान्तकारी भानु, शशि भूमिसुतो बुधश्च, गुरुश्च शुक्रः शनिराहुकेतव, सर्वे ग्रहाः शान्तिकरा भवन्तु। देवानां च ऋषीणां च गुरुकाञ्चन सन्निभो, बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। अथ श्री बृहस्पतिकवचम्। अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम्, अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिम्। बृहस्पतिः शिरः पातु, ललाटं पातु मे गुरुः, कर्णो सुरगुरुः पातु, नेत्रे मे अभीष्टदायकः, जीवां पातु सुराचार्यो, नासां वेवेदपारगः, मुखं मे पातु सर्वज्ञो, कंठं मे देवता गुरुः, भुजाङ्गागिरिसः पातु, करो पातु शुभप्रदः, स्तनो मे पातु वागीशः, कुक्षी मे शुभलक्षणः, नाभिकेव गुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगवध्यम्, उरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो, पादो विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि, रक्षन्मे सर्वतो गुरुः। इत्येतकवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः, सर्वं कामवाप्नोति, सर्वत्र विजयी भवेत्।